श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम्। प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकम्
रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदम् दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणम् समागत्य महाभक्त्या दण्डवत् पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलम् रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः। सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम्। याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः। सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानां
इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम् प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदं दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणं समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलं रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः। सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम् याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः। सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणं यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते
पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम्। प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं
दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहम् धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनम् स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदम् दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणम् समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलम् रुद्र यत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम्। याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणानाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम् वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम् याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं
सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम् प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकं रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदं दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणं समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलं रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः। सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम् याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः
स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे। अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते। आदित्यादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम्। प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं
सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदम् दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणं समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलं रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रं याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजस्सौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणं यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम् वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम् याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च
दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम् प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदं दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणं समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलं रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः। सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम्
याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः। सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणं यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि
दीर्घायुरर्थबलवीर्यसुतादिकानि दक्षिणामूर्तिस्तोत्रम् प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदं दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणं समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलं रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम् याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणं यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम् वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम् याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम् श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं
मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम् प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकं रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतं
उपासकानां सर्वेषामभीष्टसकलप्रदम् दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणम् समागत्य महाभक्त्या दण्डवत् पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलम् रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः। सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम्। याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः। सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च
श्रीभास्करं मृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम् प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदम् दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणं समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलं रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः। सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रं याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः। सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणं यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते
पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम्। प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं
दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहम् धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनम् स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदम् दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणम् समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलम् रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम्। याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः। सूर्याय वेधसे अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते आदित्यादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्। श्रीभास्कराष्टकम्। श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भवमुकुन्दशिवस्वरूपं श्रीभास्करं भुवनबान्धवमाश्रयामि। मार्ताण्डमीशमखिलात्मकमंशुमन्तम् आनन्दरूपमणिमादिकसिद्धिदं च आद्यन्तमध्यरहितं च शिवप्रदं त्वां श्रीभास्करं नतजनाश्रयमाश्रयामि। सप्ताश्वमभ्रमणिमाश्रितपारिजातं जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिं श्रीभास्करं ग्रहगणाधिपमाश्रयामि। पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकं निगमवेद्यमहस्करं त्वां श्रीभास्करं कमलबान्धवमाश्रयामि। प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं
सर्वात्मकं सकललोकहरं प्रसन्नं श्रीभास्करं जगदधीश्वरमाश्रयामि। ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि। सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि। आदित्यमार्तजनरक्षकमव्ययं च छायाधवं कनकरेतसमग्निगर्भं सूर्यं कृपालुमखिलाश्रयमादिदेवं लक्ष्मीनृसिंहकविपालकमाश्रयामि। श्रीभास्कराष्टकमिदं परमं पवित्रं यत्र श्रुतं च पठितं सततं स्मृतं च तत्र स्थिराणि कमलाप्तकृपाविलासैर्दीर्घायुरर्थबलवीर्यसुतादिकानि दीर्घायुरर्थबलवीर्यसुतादिकानि। दक्षिणामूर्तिस्तोत्रम् प्रलम्बितजटाबद्धं चन्द्ररेखावतंसकं नीलग्रीवं शरच्चन्द्रचन्द्रिकाभिर्विराजितं गोक्षीरधवलाकारं चन्द्रबिम्बसमाननं सुस्मितं सुप्रसन्नं च स्वात्मतत्त्वैकसंस्थितं गङ्गाधरं शिवं शान्तं लसत्केयूरमण्डितं सर्वाभरणसंयुक्तं सर्वलक्षणसंयुतं वीरासने समासीनं वेदयज्ञोपवीतिनं भस्मधाराभिरामं तं नागाभरणभूषितं व्याघ्रचर्माम्बरं शुद्धं योगपट्टावृतं शुभं सर्वेषां प्राणिनामात्मज्ञानपस्मारपृष्ठतः विन्यस्तच्चरणं सम्यग्ज्ञानमुद्राधरं हरं सर्वविज्ञानरत्नानां कोशभूतं सुपुस्तकं दधानं सर्वतत्त्वाक्षमालिकां कुण्डिकामपि स्वात्मभूतपरानन्दपराशक्त्यर्धविग्रहं धर्मरूपवृषोपेतं धार्मिकैर्वेदपारगैः मुनिभिः संवृतं मायावटमूलाश्रितं शुभम् ईशानं सर्वविद्यानामीश्वरेश्वरमव्ययम् उत्पत्त्यादिविनिर्मुक्तम् ओङ्कारकमलाशनं स्वात्मविद्याप्रदानेन सदा संसारमोचकम् रुद्रं परमकारुण्यात् सर्वप्राणिहिते रतम् उपासकानां सर्वेषामभीष्टसकलप्रदं दक्षिणामूर्तिदेवाख्यं जगत्स्वर्गादिकारणं समागत्य महाभक्त्या दण्डवत्पृथिवीतले प्रणम्य बहुशो देवं समाराध्य यथा बलं रुद्रयत्ते मुखं तेन दक्षिणं पाहि मामिति उक्त्वा पुनः पुनर्देवं पूजयामास भक्तितः। सूतसंहितान्तर्गतं दक्षिणामूर्तिस्तोत्रं सम्पूर्णम्। सूर्यस्तोत्रम् याज्ञवल्क्य उवाच नमः सवित्रे द्वाराय मुक्तेरमिततेजसे ऋग्यजुस्सामभूताय त्रयीधाम्ने च ते नमः। नमोऽग्निसोमभूताय जगतः कारणात्मने भास्कराय परं तेजःसौम्नरुचिबिभ्रते कलाकाष्ठानिमेषादिकालज्ञानात्मरूपिणे ध्येयाय विष्णुरूपाय परमाक्षररूपिणे बिभर्ति यत्सुरगणा नाप्यायेन्दुं स्वरश्मिभिः
स्वधामृतेन च पितृस्तस्मै तृप्तात्मने नमः। हिमाम्बुघर्मवृष्टीनां कर्ता भर्ता च यः प्रभुः तस्मै त्रिकालरूपाय नमः सूर्याय वेधसे। अपहन्ति तमो यश्च जगतोऽस्य जगत्पतिः तस्य धामधरो देवो नमस्तस्मै विवस्वते। सत्कर्मयोग्यो न जनो नैवापः शुद्धिकारणम् यस्मिन्ननुदिते तस्मै नमो देवाय भास्वते। स्पृष्टो यदंशुभिर्लोकः क्रियायोग्यो हि जायते पवित्रकारणात्माय तस्मै शुद्धात्मने नमः। नमः सवित्रे सूर्याय भास्कराय विवस्वते। आदित्यादिभूताय देवादीनां नमो नमः। हिरण्मयं रथं यस्य केतवो मृतवाजिनः वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। वहन्ति भुवनालोकचक्षुषं तं नमाम्यहम्। याज्ञवल्क्यकृतं सूर्यस्तोत्रं सम्पूर्णम्